ನಮಸ್ತೆ ನನ್ನೆಲ್ಲ ಅಧ್ಯಾತ್ಮ ಬಂಧುಗಳಿಗೆ ಶುಭ ಶುಕ್ರವಾರ. ಸ್ನೇಹಿತರೆ, ಇವತ್ತು ನವರಾತ್ರಿಯ ಎರಡನೇ ದಿನವನ್ನು ನಾವು ಆಚರಣೆ ಮಾಡ್ತಾ ಇದ್ದೀವಿ. ಈ ದಿನ ನಾವು ತಾಯಿ ದುರ್ಗಾದೇವಿಯನ್ನು ಬ್ರಹ್ಮಚಾರಿಣಿ ರೂಪದಲ್ಲಿ ಆರಾಧನೆಯನ್ನು ಮಾಡ್ತೀವಿ. ಹಾಗಾಗಿ ಈ ದಿನ ನಾನು ನಿಮಗೆ ಬ್ರಹ್ಮಚಾರಿಣಿಯ ಒಂದು ವಿಶೇಷ ಸ್ತೋತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡ್ತಾ ಇದ್ದೀನಿ. ಈಕೆ ಮಂಗಳ ಗ್ರಹದ ಅಧಿಪತಿ. ಸ್ನೇಹಿತರೆ, ಯಾರಿಗೆಲ್ಲ ಜಾತಕದಲ್ಲಿ ಮಂಗಳ ದೋಷ ಇದೆ, ಮಂಗಳ ಗ್ರಹ ನಿಮಗೆ ಸರಿಗಿಲ್ಲ, ಈ ರೀತಿಯಾದಂತಹ ಮಾತುಗಳನ್ನೆಲ್ಲ ಕೇಳಿರ್ತೀರಲ್ವಾ, ಅಂಥವರು ತೊಂದರೆ ಇಲ್ಲದೆ ಇವತ್ತು ಸಾವಕಾಶವಾಗಿ ಈ ಸ್ತೋತ್ರವನ್ನು ಪಾರಾಯಣವನ್ನು ಮಾಡಿರಿ. ತುಂಬ ವಿಶೇಷವಾದಂಥ ಅನುಗ್ರಹವಾಗುತ್ತೆ ಅನ್ನುವಂಥದ್ದು. ಯಾಕಂದರೆ ಈ ನವರಾತ್ರಿ ಅನ್ನುವಂಥದ್ದು ನಮಗೆ ಸಿದ್ಧಿಗಳನ್ನು ಮಾಡಿಕೊಳ್ಳಿಕ್ಕೆ ಬಹಳ ವಿಶೇಷವಾದಂಥ ಒಂದು ದಿನ. ಈ ಒಂದು ದಿನದಲ್ಲಿ ನಾವು ಸ್ತೋತ್ರ ಪಾರಾಯಣಗಳನ್ನು ಮಾಡುವಂಥದ್ದು ನಮಗೆ ತುಂಬ ವಿಶೇಷ ಅನುಗ್ರಹಗಳನ್ನು ಮಾಡುತ್ತೆ. ಮಾಡೋಕ್ಕಾಗದೇ ಇರುವಂಥದ್ದು ಅಂಥವರು ಕೇಳಿಸ್ಕೊಂಡ್ರೂ ಕೂಡ ಅಷ್ಟೇ ಫಲವನ್ನು ಪಡ್ಕೊಳ್ತೀರಿ ಅನ್ನುವಂಥದ್ದು. ಬನ್ನಿ, ಶ್ಲೋಕ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. 108 ಬಾರಿ ಶ್ಲೋಕ ಪಾರಾಯಣವನ್ನು ಮಾಡ್ತಾ ಇದ್ದೀನಿ. ತಪ್ಪದೆ ತಾವೆಲ್ಲರೂ ಕೂಡ ಕೇಳಿಸ್ಕೊಳ್ಳಿ. ತಾಯಿ ದುರ್ಗಾದೇವಿಯ ವಿಶೇಷ ಅನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರರಾಗಿ ಅಂತ ಹೇಳ್ತಾ ಬನ್ನಿ, ಶ್ಲೋಕ ಪಾರಾಯಣ ಶುರು ಮಾಡೋಣ. ದಧಾನಕರಪದ್ಮಾಭ್ಯಾಂ ಅಕ್ಷಮಾಲಾಕಮಂಡಲು ದೇವಿ ಪ್ರಸೀದತು ಮಯಿ ಬ್ರಹ್ಮಚಾರಿಣ್ಯನುತ್ತಮಾ. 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 दधानकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। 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 दधानकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा।